अग्निसूक्तम् अग्निमीले पुरोहितं यज्ञस्य देव मृत्विजं होतारं रत्नदातमम् अग्निः पूर्वेभिरऋषि विरीक्षो नूतनैरुत स देवाना येह वक्षति अग्निना रयिमश्रवत् पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्रेयं यज्ञमध्वरं विश्वतः परिभूरसि स देवेषु गच्छति अग्निरहोतां कविऋतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत् यदङ्गदाशुषे त्वमग्रे भद्रं करिष्यसि तवेतत्सत्यमगिरः उप त्वाग्रे दिवे दिवे दोषावस्तर्धिया वयं नमो भारत येमसि राजतमध्वराणां गोपामृतस्य दीदिवं वर्धमानं स्वेदमे स नः पितेव सूनवेग्रे सूपयानो भव स च स्वानः स्वस्तये।